Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः डॉक्टर गणेश हेगडे। अथ वार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य केरलं गमिष्यति। अस्मिन् अवसरे श्री मोदी तिरुवनन्तपुरे विभिन्नानां विकासात्मक परियोजनानां शिलान्यासम्, उद्घाटनं, ध्वजप्रदर्शनं च करिष्यति। सः अस्मिन् अवसरे सभामपि सम्बोधयिष्यति। परियोजनाः रेल सम्पर्कः, नगरीय जीविका, विज्ञानं, नवीनता च, नागरिक केन्द्रित सेवाः, उन्नत स्वास्थ्य सेवा च इत्यादिषु प्रमुखक्षेत्रेषु व्याप्ताः सन्ति, येन प्रधानमन्त्रिणः ध्यानं समावेशीय वृद्धौ, प्रौद्योगिक्याः उन्नतौ, नागरिकाणां जीवनस्य गुणवत्तायाः परिष्कारे च निरन्तरं प्रतिबिम्बितं वर्तते। उपराष्ट्रपतिः सीपी राधाकृष्णन्वर्यः अद्यारभ्य ओडिशा पश्चिमबङ्गयोः यात्रायां भविष्यति। अस्मिन् अवसरे उपराष्ट्रपतिः संस्कृति मन्त्रालयेन कटक कोलकाता नगरयोः आयोजिते पराक्रम दिवस समारोहे भागं च भजिष्यति। वैद्युतीय तथा सूचना प्रौद्योगिकी मन्त्री श्री अश्विनी वैष्णवः उक्तवान् यत् भारतं विश्वसनीय मूल्यशृङ्खला सहभागी देशः अथ समावेशीय वृद्धौ केन्द्रितश्च वर्तते। ह्यः दावोस इत्यत्र विश्व आर्थिक मञ्चस्य पार्श्वे एकस्य निजमाध्यम साक्षात्कारे श्री वैष्णवः सूचितवान् यत् भारतं AI आर्किटेक्चर, एप्लिकेशन, मॉडेल, चिप, इन्फ्रा तथा ऊर्जा च इत्येतैः समाविष्टायाः कृत्रिमबुद्धेः 5 अपि स्तरेषु कार्यं कुर्वन् वर्तते। नवीकरणीय ऊर्जा मन्त्री प्रह्लाद जोशी प्रोक्तवान् यत् भारतस्य ऊर्जा संक्रमणं, औद्योगिकीकरणं, उद्योगसृजनं, वैश्विक प्रतिस्पर्धां च चालयति, उदयमान अर्थव्यवस्थायै एकं प्रतिरूपं प्रयच्छति। दावोस इत्यत्र विश्व आर्थिक मञ्चस्य वार्षिक सभायाः एकस्मिन् सत्रे सम्बोधयन् मन्त्री उक्तवान् यत् भारतेन स्वच्छ ऊर्जा जनकेन्द्रित विकासान्दोलन रूपेण परिवृता, तथैव स्वच्छ ऊर्जया ऊर्जा सुरक्षा सुदृढीकृता, ऊर्जा व्ययोऽपि न्यूनीकृतः। ह्यः प्रधानमन्त्री श्री नरेन्द्र मोदी ब्राजीलस्य राष्ट्रपतिः लूला ड सिल्वा इत्यस्मात् दूरभाषं प्राप्तवान्। अस्मिन् अवसरे उभौ नेतारौ भारत ब्राजील रणनीतिक सहभागिताम् इतोपि सुदृढां कर्तुम् आगामि समये अपि अधिक औन्नत्यं प्रति नेतुं स्वप्रतिबद्धतायाः पुनः पुष्टिं कृतवन्तौ। विदेशमन्त्रालयेन विज्ञप्तौ उक्तं यत् द्वयोः नायकयोः मध्ये परस्परहितस्य क्षेत्रीय वैश्विक विषयेषु विचारविनिमयः अभवत्। अद्य देशस्य विभिन्नेषु भागेषु वसन्तपञ्चमी महोत्सवः, सरस्वती पूजा च धार्मिक उत्साहेन श्रद्धया च आचर्यते। अस्मिन् अवसरे जनाः, विशेषतः छात्राः, विद्याकाङ्क्षिणः प्रज्ञाज्ञानयोः देवीं सरस्वतीं पूजयन्ति। वसन्तपञ्चमी वसन्त ऋतोः आगमनस्य, नूतन आरम्भस्य, प्रकृतेः सौन्दर्यस्य च सूचिका अपि वर्तते। गुलमार्गस्य प्रसिद्धं स्काई रेसॉर्ट तथा काश्मीर उपत्यकायाः अन्येषु कतिपयेषु क्षेत्रेषु श्रीनगरे च तीव्रवेगयुक्त वायुना सह नवीन हिमपातः अभवत्। बारामुल्ला मण्डलस्य गुलमार्गे ह्यः सायङ्काले हिमपातस्य आरम्भः जातः। एप्रिल मासस्य प्रथमदिनाङ्कात् जनगणना आरप्स्यते। सर्वकारेण 33 प्रश्नाः सूचिताः, ये च जनगणनायाः प्रथमचरणस्य कालखण्डे नागरिकाणां पुरतः स्थापिताः भविष्यन्ति। जनगणना 2027 इत्यस्य प्रथमचरणस्य गृहसूचीकरणसञ्चालनम् अस्मिन् वर्षे एप्रिल मासस्य प्रथमदिनात् 30 सितम्बर पर्यन्तं प्रत्येकेन राज्येन, केन्द्रशासित प्रदेशेन च निर्दिष्टे 30 दिवसीय कालमितौ भविष्यति।
बैडमिण्टन् क्रीडायां भारतस्य लक्ष्यसेनः अद्य जकार्तानगरे इण्डोनेशिया मास्टर्स् इति पुरुषाणाम् एकल क्वार्टर फाइनल क्रीडायां थाईलैण्ड देशस्य पनित चाफोन इत्यमुं विरुध्य क्रीडिष्यति इति वार्ताः।